श्री श्रीदीपलक्ष्मीस्तोत्रम् दीपस्त्वमेव जगतां दयितारुचिस्ते दीर्घं तमप्रतिनिवर्त्यम् इदं युवाभ्यां स्तव्यं स्तवः प्रियमतः शरणोक्तिवश्यम् स्तोतु भवन्तम् अभिलषति जन्तुरेशः दीपं पापहरोणृ दीप आपन्निवारकः दीपो विधत्ते सुकृतं दीपसम्पत्प्रधायकः तुष्टिदो दीपः पितॄणां प्रीतिदायकः दीपज्योतिः परं ब्रह्मः दीपज्योतिजनार्दनः दीपो हरतु मे पापं सन्ध्यादीपनमोऽस्तु ते शुभं कुरुष्य कल्याणम् आरोग्यं सुखसम्पदं मम बुद्धिप्रकाशं च दीपज्योतिर्नमोऽस्तु ते या स्त्रीपतिव्रता लोके गृहं दीप्तैस्तु पूरयेत् दीपप्रदक्षिणं कुर्यात् सा भवेद्वै सुमङ्गला